ब्रह्मजज्ञानं प्रथमं पुरस्तादिसेवथा सूचो वेन आवः सपत्न्या उपमासिनिष्ठाः सतस्य योनिम सतस्य विवाह इदं विष्णुर्विचिक्रमे त्रेधानि तद्धे पदम् समूढमस प्रागुं सुरे स्वाहा नमस्ते रुद्रमन्यवोदो देहिवे नमः बाहुव्यामुदते नमः ब्रह्मणे नमः विष्णवे नमः रुद्राय नमः ध्यानं समर्पयामि वर्तमानो निवेशन्नामृतमृतं च हिरण्येन सवितारथेन देवो जाति भुवनानि पश्यन्नाघ्रणीय नमः ओम हरि ओम स्वस्ति न इंद्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो इष्टनेमि स्वस्ति नो बृहस्पतिर्धातु धातु बृहदस्वामृतः वृष्णिमातरः सुमञ्जामानो विदधेव जन्मयाग्नि जेवावनवः सोरक्षक्षसो विश्वेनो देवा अवसागमन्यः भद्रं गणेभिः शृणुयाम देवा भद्रं पश्येमाशविजात्राः स्थिरैरङ्गैः सुष्ठुवागुं सतनुर्भिवसे महिदेव हितं जधायुः कथमिन्नु सरदो अन्तिदेवायत्राणशिखराजरसं तनूनां मा पुत्रासो चतुर्पितरो भवन्ति मानो मध्यारेकतायुर्गन्तोः अदितिदेवरदितिरन्तरिक्षमदितिर्माता सविता सुपुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जतमदितिर्च नित्वं मा देवो शान्तिरञ्जिकुं शान्ति पृथिवी शान्तिरापः शांति रोगतया शांति वनस्पतया शांति विश्वदेवा शांति ब्रह्म शांति सर्वगुण शांतिरेव शांति सामा शांतिरेधीयतो यतः समयते ततो नो अभयंक्रो सन्नः कुप्रजाभ्यो भयन्ना पशुभ्यः विश्वानि देव सतुसुरितानि परासु अजद्वद्रन्तन्न आसु सुशांतिर्भवतु सर्व अरिष्टशान्तिर्भवतु निर्विघ्नमस्तु स्वस्ति श्रीमन्महागणाधिपतये नमः लक्ष्मीनारायणाभ्यां नमः उमामहेश्वराभ्यां नमः वाणीहिरण्यगर्भाभ्यां नमः सजीवनंदराभ्यां नमः मातापितृकमलेभ्यो नमः इष्टदेवताभ्यो नमः कुलदेवताभ्यो नमः ग्रामदेवताभ्यो नमः स्थानदेवताभ्यो नमः वास्तुदेवताभ्यो नमः एतत्कर्मप्रधानदेवताभ्यो नमः सर्वेभ्यो देवेभ्यो नमः सर्वेभ्यो ब्राह्मणेभ्यो नमः सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः सन्मङ्गलमूर्तये नमः सदगुंसेना अजय सागमेन्द्रः नन्दीश्वराय नमः ध्यानं समर्पयामि वीरभद्र ध्यानम् ओम भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षविजात्राः स्थिरैरङ्गैः सुष्ठुवागुं सस्तनूर्भिवसेमहि देवहितं जधायुः वीरभद्रायै नमः ध्यानं समर्पयामि कुबेर ध्यानम् ओम कुपितं जमन्तोद्यचित्ताद्यादान्त्यानुपूर्वं वियूयैका करुणानि भोजनानि जे बहिरिकोणम् उक्तिं जसन्ति कुबेराय नमः ध्यायिगम्बरं करुणाकरं जगदीश्वरं जय शम्भुनाथ दिगम्बरं करुणाकरं जगदीश्वरं भवतारणं भयहारणं भयतारणं भवतारणं करुणाकरं जगदीश्वरं जय शम्भुनाथ दिगम्बरं करुणाकरं जगदीश्वरं मृगछाल अङ्गसुशोभितं करमालदण्डविराजितं मृगछाल अङ्गसुशोभितं करमालदण्डविराजितं यमकालपाशविमोचकं करुणाकरं विनाशकं हे कामदाहनकारणं श्रीगणेशस्कन्दनमाश्रितं करुणाकरं जगदीश्वरं जय शम्भुनाथ दिगम्बरं करुणाकरं जगदीश्वरं हे आशुतोष शशाङ्कशेखर चन्द्रमौलिमृत्युञ्जयं हे अम्बय ओषधीभुपयो दिव्यन्तरिक्षेपयोधाः पयस्वतिः प्रदिशः शान्तमहिजाम्मा ॐ भूर्भुवस्वः साम्ब सदाशिवाय नमः पयः स्नानं समर्पयामि पयः स्नानान्ताचमनीयं जलं समर्पयामि दधि स्नानम् ज्येष्ठोरसवस्य भाजिनः सुरभिनो मुखाकरत्रण आयोगुं खितारिखत जलं समर्पयामि घृति सन्निघृते श्रितो घृतमुष्य धाम्मा अनुपधमावहमादय स्वाहा त्रेतम्बरकवक्षिहव्यम्मा ओम मधुवातारितायते मधुक्षरन्ति सिन्धवः माध्विनः सन्तोषधेः मधुरक्तोक्षतो मधुपार्थिवगुङ्रजः मधुदेवरस्तु नः पिता मधुं मानो वनस्पतिर्धुमा अतु सूर्यः माध्विनगावो भवन्तु नः ओम